नखानामुद्योतैः नखानामुद्योतैः नवनलिनरागं विहसताम् नवनलिनरागं विहसताम् नखानामुद्योतैः नवनलिनरागं विहसताम् कराणान्ते कान्तिम् कराणान्ते कान्तिम् कथयामः कथमु मे कथयामः कथमु मे कराणान्ते कान्तिम् कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलम् भजतु कलया हन्तकमलम् कयाचिद्वा साम्यं भजतु कलया हन्तकमलम् यदि क्रीडल्लक्ष्मी चरणतललाक्षा रसजनम् यदि क्रीडल्लक्ष्मी चरणतललाक्षा रसजनम् यदि क्रीडल्लक्ष्मी चरणतललाक्षा रसजनम् नखानामुद्योतैः नवनलिनरागं विहसताम् कराणान्ते कान्तिम् कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलम् यदि क्रीडल्लक्ष्मी चरणतललाक्षा रसजनम् नखानामुद्योतैः नवनलिनरागं विहसताम् कराणान्ते कान्तिम् कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलम् यदि क्रीडल्लक्ष्मी चरणतललाक्षा रसजनम् नेक्स्ट समं देवि स्कन्दद्विपवदन पीतं स्तनयुगम् समं देवि स्कन्दद्विपवदन पीतं स्तनयुगम् समं देवि स्कन्दद्विपवदन पीतं स्तनयुगम् तवेदं नः खेदं हरतु सततं प्रस्नुतमुखम् हरतु सततं प्रस्नुतमुखम् तवेदं नः खेदं हरतु सततं प्रस्नुतमुखम् यदा लोक्या शङ्काकुलितहृदयो हासजनकः यदा लोक्या शङ्काकुलितहृदयो हासजनकः यदा लोक्या शङ्काकुलितहृदयो हासजनकः
स्वकुम्भौ हेरम्बः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति परिमृशति हस्तेन झटिति स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रश्नुतमुखम् यदालोक्याशङ्काकुलितहृदयोः स जनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रश्नुतमुखम् यदालोक्याशङ्काकुलितहृदयोः स जनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति नेक्स्ट अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो न गपति पताके मनसिनः न सन्देहस्पन्दो न गपति पताके मनसिनः पिबन्तौ तौ यस्मात् अविदितवधू सङ्गरसिकौ पिबन्तौ तौ यस्मात् अविदितवधू सङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो न गपति पताके मनसिनः पिबन्तौ तौ यस्मात् अविदितवधू सङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो न गपति पताके मनसिनः पिबन्तौ तौ यस्मात् अविदितवधू सङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ नेक्स्ट वाहत्यम्ब स्तम्भेर मदनुज कुम्भ प्रकृतिभिः वाहत्यम्ब स्तम्भेर
कुम्भप्रकृतिभिः वाहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः समारब्धाम् मुक्तामणिभिरमलाम् हारलतिकाम् समारब्धाम् मुक्तामणिभिरमलाम् हारलतिकाम् समारब्धाम् मुक्तामणिभिरमलाम् हारलतिकाम् कुचाभोगो बिम्बाधररुचिभिरन्तशबलिताम् कुचाभोगो बिम्बाधररुचिभिरन्तशबलिताम् कुचाभोगो बिम्बाधररुचिभिरन्तशबलिताम् प्रतापव्यामिश्राम् पुरदमयितुः कीर्तिमिवते प्रतापव्यामिश्राम् पुरदमयितुः कीर्तिमिवते वाहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः समारब्धाम् मुक्तामणिभिरमलाम् हारलतिकाम् कुचाभोगो बिम्बाधररुचिभिरन्तशबलिताम् प्रतापव्यामिश्राम् पुरदमयितुः कीर्तिमिवते वाहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः समारब्धाम् मुक्तामणिभिरमलाम् हारलतिकाम् कुचाभोगो बिम्बाधररुचिभिरन्तशबलिताम् प्रतापव्यामिश्राम् पुरदमयितुः कीर्तिमिवते तवस्तन्यं मन्ये धरणिधरकन्ये हृदयतः तवस्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता कवीनां प्रौढानाम्
अजनिकमनीयः कवयिता तवस्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता तवस्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता. Let us practice once. नखानामुद्योतैः नवनलिनरागं विहसतां कराणान्ते कान्तिं कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखम् यदालोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भो हेरम्बः परिमृशति हस्तेन झटिति आमोते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो न गपति पताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ वाहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिरमलां हारलतिकाम् कुचाभोगोबिम्बाधररुचिभिरन्तश्शबलिताम् प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तवस्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता.